अथ 56 सर्गः। उपविष्टास्तु ते सर्वे यस्मिन् प्रायम् गिरिस्थले हरयो गृध्रराजश्च तम् देशमुपचक्रमे सम्पातिर्नाम नाम्ना तु चिरजीवी विहङ्गमः भ्राता जटायुषः श्रीमान् विख्यातबलपौरुषः कन्दरादभिनिष्क्रम्य स विन्ध्यस्य महागिरेः उपविष्टान् हरीन् दृष्ट्वा हृष्टात्मा गिरमब्रवीत् विधिः किल नरम् लोके विधानेनानुवर्तते यथायम् विहितो भक्ष्यश्चिरान् मह्यमुपागतः परम्पराणाम् भक्षिष्ये वानराणाम् मृतम् उवाचैतद्वचः पक्षी तान्निरीक्ष्य प्लवङ्गमान् तस्य तद्वचनम् श्रुत्वा भक्ष्यलुब्धस्य पक्षिणः अङ्गदः परमायस्तो हनूमन्तमथाब्रवीत् पश्य सीतापदेशेन साक्षाद्वैवस्वतो यमः इमम् देशमनुप्राप्तो वानराणाम् विपत्तये रामस्य न कृतम् कार्यम् न कृतम् राजशासनम् हरीणामियमज्ञाता विपत्तिः सहसा गता वैदेह्याः प्रियकामेन कृतम् कर्म जटायुषा गृध्रराजेन यत्तत्र श्रुतम् वस्तदशेषतः तथा सर्वाणि भूतानि तिर्यज्ञो निगतान्यपि प्रियम् कुर्वन्ति रामस्य त्यक्त्वा प्राणान् यथा वयम् अन्योन्यमुपकुर्वन्ति स्नेहकारुण्ययन्त्रिताः ततस्तस्योपकारार्थम् त्यजतात्मानमात्मना प्रियम् कृतम् हि रामस्य धर्मज्ञेन जटायुषा राघवार्थे परिश्रान्ता वयम् सन्त्यक्तजीविताः कान्ताराणि प्रपन्ना स्म न च पश्याम मैथिलीम् ससुखी गृध्रराजस्तु रावणेन हतोरणे मुक्तश्च सुग्रीवभयाद्गतश्च परमाम् गतिम् जटायुषो विनाशेन राज्ञो दशरथस्य च हरणेन च वैदेह्याः संशयम् हरयो गताः रामलक्ष्मणयोर्वासमरण्ये सह सीतया राघवस्य च बाणेन वालिनश्च तथा वधः रामकोपादशेषाणाम् रक्षसाम् च तथा वधम् कैकेय्या वरदानेन इदम् च विकृतम् कृतम् तदसुखमनुकीर्तितम् वचो भुवि पतितांश्च निरीक्ष्य वानरान् भृशचकितमतिर्महामतिः कृपणमुदाहृतवान् स गृध्रराजः तत्तु श्रुत्वा तथा वाक्यमङ्गदस्य मुखोद्गतम् अब्रवीद्वचनम् गृध्रस्तीक्ष्णतुण्डो महास्वनः कोऽयम् गिरा घोषयति प्राणैः प्रियतरस्य मे जटायुषो वधम् भ्रातुः कम्पयन्निव मे मनः कथमासीज्जनस्थाने युद्धम् राक्षसगृध्रयोः नामधेयमिदम् भ्रातुश्चिरस्याद्य मया श्रुतम् इच्छेयम् गिरिदुर्गाच्च भवद्भिरवतारितुम् यवीयसो गुणज्ञस्य श्लाघनीयस्य विक्रमैः अतिदीर्घस्य कालस्य परितुष्टोऽस्मि कीर्तनात् तदिच्छेयमहम् श्रोतुम् विनाशम् वानरर्षभाः भ्रातुर्जटायुषस्तस्य जनस्थाननिवासिनः तस्यैव च मम भ्रातुः सखा दशरथः कथम् यस्य रामः प्रियः पुत्रो ज्येष्ठो गुरुजनप्रियः सूर्यांशुदग्धपक्षत्वान्न शक्नोमि विसर्पितुम् इच्छेयम् पर्वतादस्मादवतर्तुमरिन्दमाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 56 सर्गः।